क्षितौ 56 विषमधिकपञ्चाशदुदके हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 62 मनसि च 64 ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् अविश्रान्तं पत्युः गुणगणकथाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। सुधा सिन्धोर्मध्ये सुरविटपि वाटीः परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवागारे मञ्चे परमशिव पर्यङ्कनिलयाम् भजन्ति त्वां धन्याः कतिजन चिदानन्दलहरी।